ब्रह्मणोपहरति एकदैव यजमानमद्यो जातं प्रपद्यामनद्यो जातायै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्रदेवेभ्यः अघोरदीपं दर्शयामि तत्पुरुषाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अग्निर्नो देवः सुविदे दधातु अष्टाविंशतिनक्षत्रदीपं दर्शयामि सर्वस्याप्तिः सर्वस्य जित्यैः सर्वमेव तेनाप्नोति सर्वं च यज्ञाग्निकृतान्तद्विशाखे तन्नो देवाः प्रवदन्तु यज्ञं पश्चात् पुरस्तादभजन्